हरे ओम नमामि दूतं रामस्य सुपदं च सुरद्रमं पीनवृत्त महाबाहुं सर्वशत्रुनिवारणं नानारत्न समायुक्त कुंडलादि विराजितं सर्वदाभीष्टदातारं सतां वै दृढमावहे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुंगाम्बोदितरंगस्य वातेन परिशोभिते नानादेशगते सद्भिः सेव्यमानं रूपोत्तमैः धूपदीपादि नैवेद्यैः पञ्चकाद्यैः स्वशक्तितः भजामि श्री हनुमन्तं हेमकांति समप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वांछितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् इति श्री व्यासराज विरचितं यंत्रोद्धारक हनुमत् स्तोत्रं संपूर्णम्। नमस्ते, वेलकम टू भारतीय कला संस्कृति फोर्थ एनुअल कल्चरल इवेंट। ड्यू टू कोविड-19 रेस्ट्रिक्शंस फॉर द फर्स्ट टाइम वी आर एक्सपेरिमेंटिंग ऑन अ डिजिटल ऑनलाइन प्लेटफॉर्म which let us make this celebration a series of events starting early this August until the end of October 2020. For those who joined us this year, Bharatiya Kala Samskriti, established in 2016, is a not-for-profit organization working to promote Indian arts and culture by providing a platform for the young talent by conducting music and dance recitals, workshops and lecture demonstrations. Bharatiya Kala Samskriti also sponsors scholarships to talented and deserving students who excel in various Indian art forms. Bharatiya Kala Samskriti also promotes rich Sanskritam language in oral and written form by conducting interactive Sanskritam classes through the Kalashala, which is currently virtual due to COVID-19 situation. Please subscribe and tune in to our YouTube channel and join us in our celebrations. Students of our Kalashala and of the gurus associated with Bharatiya Kala Samskriti will be exhibiting a bouquet of talents of music, dance and cultural heritage of Sanskritam language. Your presence and blessings are certainly needed and much appreciated by our family of gurus, parents, participants and well-wishers in this journey of exploring Indian art forms. Thank you. Bharatiya Kala Samskriti's Kalashala is established with the vision of encouraging all who are interested in learning various art forms and practices related to our precious Indian culture like dance, music, instruments and even Sanskritam. Yes, Sanskritam, the divine language known to all of us as the Deva Bhasha. Over the years, Bharatiya Kala Samskriti has nurtured the interest of many Sanskritam enthusiasts. A few of these dynamic learners are eager to share their new language skill with us all on the occasion of Bharatiya Kala Samskriti's fourth annual cultural event series. Please watch, like and encourage these enthusiastic learners. Thank you. नमस्कारः, मम नाम मधुलिका। अहम् इदानीं
कानिचन संस्कृत श्लोकान् पठामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। अन्नपूर्णे सदा पूर्णे शङ्कर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। हर पापानि हरतात् शिवो दत्तां सदाशिवं। न जानामीति नो ब्रूयात् सर्वज्ञ पदभाग्यतः। आसन्नाय सुदूराय गुप्ताय प्रकटात्मने सुलभायाति दुर्गाय नमश्चित्राय शम्भवे। ध्येयः सदा सवित्रमण्डलमध्यवर्ति नारायण सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मय वपुद्धृत शङ्खचक्रः। तं सूर्यं जगतां नाथं ज्ञान विज्ञान मोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायः पतये नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोतमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वं मरोगिता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणाद् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। वयं प्रतिदिनम् एतान् श्लोकान् पठामः वा? धन्यवादः। हरिः ओम्। सुप्रभातम्। मम नाम राणी। भवन्तः जानन्ति मम प्रियकालः कः? ग्रीष्मकालः। यतः तस्मिन् काले अनेक आम्रफलानि अहं
आस्वादयामि। अत्य अहम् एकम् आम्रक्षीरप्रसादं कथं करणीयम् इति वदामि। मम पुरतः त्रीणि विविधानि आम्रफलानि सन्ति। एतस्य नाम बंगिनपल्ली, एतस्य नाम लंगरः, एतस्य नाम अल्फोन्सो आम्रफलानि। एतेभ्यः रसम् अवपीडनीयम्। द्वौ चषकौ परिमित क्षीरं मिश्रणं करणीयम्। मिश्रकं द्वौ निमिषौ चालयतु। झटिति आम्रक्षीरप्रसादं सिद्धं, भगवान् कृष्णं समर्पितुं सिद्धम्। अन्येषु कालेषु आम्रफलास्थाने कदलीफलमपि उपयुक्तम्। भवन्तः आम्रक्षीरप्रसादम् आस्वादनं कुर्वन्तु। धन्यवादः। प्लीज सब्सक्राइब टू भारतीय कला संस्कृतिस यूट्यूब चैनल एंड ट्यून इन एवरी ट्यूसडे टू लिसन टू सम मोर श्लोकास, सुभाषितम्स, कॉन्वर्सेशंस एंड मेनी मोर। थैंक यू।